गोवर्धना जलोधर्ता गोपाल सर्वपालकः अजो निरञ्जनः कामाज्जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारका नायको बली वृन्दावनान्त सञ्चारी तुलसी रामभूषणः समन्तगमने हर्ता नरनारायणात्मकः कुब्जागन्धारविलिप्ताङ्गो मायी परमपूरुषः मुष्टिकासूरजानूरा मल्लयुद्धविशारदः संसारवैरिकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाविशनकरसकः सुजपालसुरज्येष्टा दुर्योधनकुलान्तकः विदुराकूरवरदो विश्वरूपप्रदर्शकः सत्यवाक्सत्यसङ्कल्पा सत्यभामारथो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनाथविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता परशिवरहावसन्तकः पार्थिसातिनभो व्यक्तो गीतामृतमहोदधिः कालीयफणमादित्यारञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परब्रह्मा पन्नगाधनवा